अथ शुश्रूषु स्थलम् बोध्यमानः स गुरुणा बोध्यमानः स गुरुणा परकायेन सर्वदा परकायेन सर्वदा तच्छुश्रूषारथशिष्यः तच्छुश्रू शुश्रूषुरिति कीर्त्यते शुश्रूषुरिति कीर्त्यते किं सत्यं किं नु वा सत्यम् किं सत्यं किं नु वा सत्यम् क आत्मा कः परः शिवः क आत्मा कः परः शिवः इति श्रवणसंसत् इति श्रवणसंसक्तो गुरोः शिष्यो विशिष्यते गुरोः शिष्यो विशिष्यते श्रुत्वा श्रुत्वा गुरोर्वाक्यम् श्रुत्वा श्रुत्वा गुरोर्वाक्यम् शिवसाक्षात्क्रियावहम् शिव साक्षात्क्रिया वहम् उपशाम्यति यः स्वान्ते उपशाम्यति यः स्वान्ते न बुध्यति गुरोर्वाक्यम् न बुध्यति गुरोर्वाक्यम् शिष्यस्य मानसम् विनाशिष्यस्य शिष्यस्य मानसम् तेजो विना सहस्रांशो तेजो विना सहस्रांशोः ते कथं स्फुरति पङ्कजम् कथं स्फुरति पङ्कजम् सूर्यस्योदयमात्रेण सूर्यस्योदयमात्रेण सूर्यस्योदय सूर्यकान्तः प्रकाशते सूर्यकान्तः प्रकाशते गुरोरालोकमात्रेण गुरोरालोकमात्रेण शिष्यो बोधेन भासते शिष्यो बोधेन भासते अद्वैतपरमानन्द अद्वैत परमानन्दा प्रबोधैक प्रकाशकम् प्रबोधैक प्रकाशकम् उपायम् शृणुया शिष्यः उपायम् शृणुया सद्गुरुम् प्राप्य साञ्जलिः सद्गुरुम् प्राप्य साञ्जलिः किं तत्त्वं परमं ज्ञेयम् किं तत्त्वं परमं ज्ञेयम् केन सर्वे प्रतिष्ठिताः केन सर्वे प्रतिष्ठिताः कस्य साक्षात् क्रिया मुक्तिः कस्य साक्षात् क्रिया मुक्तिः कथयेति समासतः कथयेति समासतः इति प्रश्ने कृते पूर्वम् इति प्रश्ने कृते पूर्वम् शिष्ये त्मना शिष्येण नियतात्मना ब्रूयात्तत्वं गुरुस्तस्मै ब्रूयात्तत्वं गुरुस्तस्मै येन स्यात् संश्रुतेर्लयः येन स्यात् संश्रुतेर्लयः ये शिव एव परं तत्त्वम् शिव एव परं तत्त्वम् चिदानन्द सदा कृतिः चिदानन्दसराकृतिः स यथार्थस्तदन्यस्य स जगतो नास्ति नित्यता जगतो नास्ति नित्यता अयथार्थ प्रपञ्चायम् अयतार्थ प्रपञ्चायम् प्रतितिष्ठति शङ्करे प्रतितिष्ठति शङ्करे प्रतिति सदात्मनि यथासु सदात्मनि यथा शुक्तौ रजतत्वं व्यवस्थितम् व्रजतत्त्वं व्यवस्थितम् शिवोऽहमिति भावेन शिवोऽहमिति भावेन शिवे साक्षात्कृते स्थिरम् शिवे साक्षात्कृते स्थिरम् मुक्तो भवति संसारात् मुक्त तो भवति संसारात् मोह ग्रन्थेर्विभेदतः मोह ग्रन्थेर्विभेदतः शिवम् भावय चात्मानम् शिवम् भावय चात्मानम् शिवादन्यम् न चिन्तया शिवादन्यम् चिन्तया एवम् स्थिरे शिवाद्वैते एवम् स्थिरे शिवाद्वैते जीवन्मुक्तो भविष्यसि जीवन्मुक्तो भविष्यसि चोदितः शिष्य एवं प्रचोदितः शिष्य गुरुणा गुणशालिना गुरुणा गुणशालिना शिवमेव जगत् पश्यन् शिवमेव जगत् पश्यन् जीवन्मुक्तोऽभिजायते जीवन्मुक्तोऽभिजायते इति शुश्रूषु स्थलम्